नमोस्तु सकलेभ्यः संस्कृतानुरागिभ्यः दर्शकेभ्यः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः संस्कृतानुरागी, यः सम्भाषणसन्देश नाम पत्रिकायाः सह सम्पादकः अस्ति। अथ असौ भारतीयज्ञानपरम्परायाः अपि विशिष्टः कश्चन प्रसारकः। तावत् अहं डॉक्टर सचिन कठाले वर्यस्य स्वागतं करोमि वार्तावल्याः साक्षात्कारक्रमे। तत्र सम्भाषणसन्देशपत्रिकायाः तत्र सह सम्पादकत्वमपि भवान् बिभर्ति। अहं ज्ञातुकामः यत् एतस्य नाम पत्रिकायाः तत्र एतस्याः पत्रिकायाः किमस्ति ऐतिह्यम् अथ पत्रपत्रिकानां विशेषतः संस्कृतपत्रपत्रिकाणां तत्र ऐतिह्यविषये भवान् संक्षिप्य यदि वदेत्। 1981 वर्षे संस्कृतस्य आन्दोलनम् आरब्धम्। वस्तुतः तस्य आन्दोलनस्य मूलं पत्रिकायाः चिन्तनमासीत् इति इतिहासरचयितारः ज्येष्ठाः वदन्ति। काचित् पत्रिका करणीया, यस्याः पत्रिकायाः आधारेण समाजे सर्वत्रापि संस्कृतं गच्छेत् इति। किन्तु पठितारः के इति प्रश्नः आसीत्। यतोहि सामान्यः जनाः संस्कृतं न जानाति स्म। विद्वांसः ये जानन्ति ते तेषां भाषाम् अन्ये अवगन्तुं न शक्नुवन्ति स्म कठिनत्वात्। अतः सरलेन संस्कृतेन काचित् पत्रिका करणीया इति चिन्तितम् आसीत्। किन्तु तदानीन्तनकाले आदौ भाषायाः प्रचारः भवतु, पठितॄणां निर्माणं भवतु, अनन्तरं पत्रिकायाः आरम्भः भवतु इति ज्येष्ठाः समाजचिन्तकाः सूचितवन्तः। अतः प्रायः 13 वर्षाणि चिन्तनस्य आरम्भानन्तरं पत्रिकया स्वीकृता। 81 सामान्यतया वर्षे चिन्तनस्य आरम्भः जातः स्यात्। सेप्टेम्बर् मासे 94 वर्षे पत्रिकायाः आरम्भः जातः। तन्नाम गतमासद्वयात् पूर्वम् एषा पत्रिका 30 वर्षीया जाता अस्ति। अतः सरलेन संस्कृतेन गृहस्य अथवा समाजस्य सर्ववयोमतां जनानां पठनयोग्यता यथा स्यात् तथा पत्रिका एषा तदा आरब्धा। इदानीमपि अत्यन्तम् आनन्देन सन्तोषेण च वक्तुं शक्नुमः, गतेषु 30 वर्षेषु एकमपि अपवादं विना निरन्तरं प्रतिमासम् एषा पत्रिका प्रकाशिता अस्ति, प्रकाश्यमाना अस्ति। अपूर्णा अङ्कः अथवा संयुक्त अङ्कः अपि एतस्याः पत्रिकायाः कदापि न आसीत्। समग्र अङ्कः सर्वदापि प्रकाशितः इति स्वाभिमानम् उद्घोषयितुम् इच्छामः। यथा चन्दमामा इत्यादि पत्रिकाः तत्र पूर्वम् आसन्, तर्हि नाम सम्भाषणपत्रिकायाः तु सर्वत्र प्रसारः अस्ति, संसारे अपि नाम भारते तु अस्ति एव, विदेशेषु अपि अस्ति। तर्हि नाम तादृशान् प्रकल्पान् भवान् तत्र कथं चिनोति, कथं वीक्षते वा? एकं तु संस्कृतक्षेत्रं पत्रिकादृष्ट्या बहु समृद्धमस्ति। तद् सामान्यतया सर्वेपि जानन्तः स्युः। मम ज्ञानानुगुणं प्रायः 70 समीपसंख्या गच्छति संस्कृतपत्रिकाणां। काश्चन पत्रिकाः मासिक्याः, वार्षिक्याः, अर्धवार्षिक्याः, त्रैमासिक्याः एवं विभिन्नपत्रिकाः यथा चन्दमामा भवता उल्लिखितं, दुर्दैवेन सा पत्रिका इदानीम् अस्तित्वं न आवहति। किन्तु बहूनि वर्षाणि यावत् तया पत्रिकया संस्कृतक्षेत्रस्य संस्कृतेन सेवा कृता। भाषादृष्ट्या अपि अत्यन्तं परिष्कृता पत्रिका इति उच्यते स्म चन्दमामा विषये। तैः क्रियमाणः पौराणिककथानां सङ्ग्रहः, विषयस्य प्रतिपादनं नितरां पूज्यं, संशयः एव नास्ति। किन्तु रसना अस्ति अथवा भारती अस्ति, रावणकाननम् इति एका पत्रिका अस्ति, संस्कृतभवितव्यम् इति अस्ति, सुधर्मा इति अस्ति। एवं यदि गणनां कुर्मः संस्कृतक्षेत्रे विद्यमानपत्रिकाणां, तर्हि 70 समीपं सा संख्या अवश्यं गच्छति। तत्तत् पत्रिकायाः केचन निर्दिष्टः विषयाः सन्ति। तं विषयम् आश्रित्य पत्रिकाः ते प्रवर्तयन्ति। सापि उत्तमा संस्कृतसेवा एव, संशयः नास्ति। गात्रं लघु वा बृहत् वा, तस्य प्रसारः अल्पस्थाने वा महत्स्थाने वा, सः अपरः विषयः इति अहं चिन्तयामि। किन्तु सर्वेपि एते पत्रिकासञ्चालकाः महान्तं परिश्रमं कृत्वा संस्कृतं जनान्तरं प्रति प्रापयन्तः सन्ति। अतः ते निश्चयेन अभिनन्द्याः सन्ति इति वयं चिन्तयामः।
सत्यम्। आधुनिकयुगीनाः वयम्, अतः प्रविधिः अपि तत्र अत्याधुनिकः जायमानः अस्ति। सम्भाषणसन्देशे तावत् मन्ये संस्कृतानुरागिणः येऽपि सन्ति, अस्मादृशाः भवादृशाः वा अन्येपि, ते सर्वे नाम वीक्षमाणाः सन्ति। तत्र ते वीक्षन्ते यत् कथमिव संस्कृत नाम सम्भाषणसन्देशे ध्वन्यङ्कनादीनामपि व्यवस्था नाम पत्रिकायाम् इदानीं जायमाना अस्ति। तस्य विषये भवान् कृपया विशदयति यत् कथमिव एतस्य तत्र प्रस्फुटनं जातम्, अथवा तत्र याचना आगता वा, अथवा स्वयमेव भवद्भिः स्वीकृतम् एवम्? एतं प्रश्नं यदि भवान् न पृष्टवान् स्यात् तथापि अहं साग्रहम् उक्तवान् अभविष्यम्। वस्तुतस्तु संस्कृतक्षेत्रे श्रवणार्थं वस्तूनि नोपलभ्यन्ते। ध्वनिपत्रिका संस्कृतक्षेत्रस्य एकमात्र ध्वनिपत्रिका सम्भाषणसन्देशः अस्ति। अन्य कुत्रापि ध्वनिपत्रिका नास्ति। ऑडियो बुक्स् इति रूपेण पुस्तकानि बहूनि स्युः, ध्वनिपत्रिका तु न कापि अस्ति इति एकः विषयः। तदतिरिच्य एषा पत्रिका ई बुक् रूपेण अपि अस्ति, जालपुटे उपलभ्यते, तेन सह सर्चेबल कंटेंट मध्येपि उपलभ्यते। तत्र विशेषः एका एव पत्रिका एकस्मिन्नेव स्थाने चतस्रुभिः लिपिभिः उपलब्धा अस्ति। केवलम् एकं क्लिक् करोतु, सा समग्रा पत्रिका संस्कृततः इंग्लिश अथवा संस्कृततः कन्नडम् अथवा संस्कृततः गुजराती इति लिपि चतुष्टये एक क्लिक मध्ये उपलब्धा भवति। एतत् तन्त्रं तु समग्रे विश्वे कस्यामपि पत्रिकायां नास्ति। अस्माकं स्वप्नः अस्ति सर्वासु अदेवनागरी लिपिषु एषा पत्रिका उपलब्धा भवेत्। प्रायः वर्षद्वये वयं तत् साधयामः। श्रमसाध्यं धनसाध्यं च तत्, किन्तु कुर्मः। बहवः जनाः देवनागरीं पठितुं न शक्नुवन्ति, कष्टम् अनुभवन्ति। ते सन्देशं तु पठन्तु, अतः तया धिया अस्माभिः तत् क्रियमाणमस्ति। ध्वनिपत्रिका विशिष्यते, लिप्यन्तरेण पठनयोग्यता अपि तस्याः पत्रिकायाः विशिष्यते। सर्वमेतद् अस्माकं जालपुटे उपलभ्यते। अवश्यं सर्वैः श्रोतव्यं, तस्य आनन्दः अनुभोक्तव्यः इति सहसम्पादकत्वेन तत् निवेदयितुम् इच्छामि। अस्तु। अन्तिमः मम प्रश्नः यत् भाषायां संस्कृतभाषायां वस्तुतः तत्र सरलता मानकता च इति तत्र युग्मद्वयम् इदानीं प्रसिद्धिम् आप्नोति। अहं तत्र विभावयामि यत् वस्तुतः नाम यः संस्कृतं जानाति तदर्थं तु सरलता अपि मानकता अपि तत्रैव अन्तर्हिते भवतः। तर्हि भवान् कथमिव तत्र वीक्षते, अथ भवान् उपसम्पादकत्वात् अथ नाम संस्कृतानुरागित्वात् कथमिव भावयेत् यत् सरलता मानकता च कथं संरक्षति भवान्, अथवा इतोपि किमपि परिष्कृतस्वरूपं तत्र भवता आनेतव्यमस्ति, परन्तु सरलता कारणात् किमपि तत्र शैथिल्यं भवति इति? न, तथा तु नास्ति। वस्तुतः मम अपेक्षया अपि अत्र तपः अस्ति मान्यस्य जनार्दन हेगडे महोदयस्य। अस्याः पत्रिकायाः सम्पादकः सः एव। तस्य प्रतिनिधिरूपेण अहं केवलम् अत्र मुखरः अस्मि। वस्तुतः एतत् सर्वं तेनैव उच्यमानम् अस्ति इति भवद्भिः भाव्यताम्। सः तु एतस्मिन् विषये अत्यन्तं परिश्रमशीलः। आगतं वस्तु यदि उत्तमम् अस्ति, प्रकाशनयोग्यम् अस्ति, तर्हि तस्य समग्रं कायाकल्पं कृत्वा सः प्रकाशयितुम् इच्छति। भाषादृष्ट्या केवलं न, तस्य सरलता यथा भवता उक्तं सोऽपि अंशः तत्र गृह्यते। अपरं पठितॄणां सौकर्यं यथा वर्धेत तया दृष्ट्या सः समग्रमपि परिश्रमं कर्तुम् इच्छति, करोति च प्रतिमासम्। अतः तस्य अत्र परिश्रमः सुमहान् अस्ति। ततः मध्यकाले प्रायः 10 वर्षाणि डॉक्टर विश्वास महोदयः अपि पत्रिकायाः सम्पादकः आसीत्। अतः एताभ्यां द्वाभ्याम् एषा पत्रिका तथैव अग्रे आनीता, यत्र सरलत्वं मानकत्वं च रक्षितं स्यात्। तावन्मात्रं न, नूतनानां पदानां सृष्टिः अपि एतस्याः पत्रिकायाः कश्चन विशेषः अस्ति। एतस्मिन् विषये यदा कदाचित् चर्चा चिन्तनं जातं, प्रायः 5,000 नूतनः शब्दः वा शब्दप्रयोगः सन्देशेन एतावत्सु 30 वर्षेषु समाजाय दत्तः स्युः इति अहं भावयामि। कठिनता मा भवतु, किन्तु सरलता शुद्धतया सह आश्रिता भवतु इति विषये सम्पादकीयः गणः नैर्भर्यम् अवश्यं दर्शयति। तेनैव एतस्याः पत्रिकायाः स्वागतं भवति। किन्तु क्वचित्
केचन विषयाः भवन्ति, यथा तत्र भाषापाकः इति एकः भागः अस्ति, स तु व्याकरणसम्बद्धः। तत्र सरलमानकतायाः विषये बहु नैर्भर्यं न दृश्यते, यतोहि शास्त्रीयानि एव वाक्यानि तत्र वक्तव्यानि भवन्ति बहुधा। अतः यत्र यत्र शक्यं तत्र तत्र सरलमानकसंस्कृतम् आश्रीयते, अन्यथा तु यथाक्रमं वयम् अग्रे गच्छन्तः स्मः। बहुशः धन्यवादाः महोदय। मन्ये तत्र भवतः प्रयासैः अथवा भवादृशानां प्रयासैः संस्कृतसम्भाषणपत्रिकायाः उत्तरोत्तरं प्रगतिः भवेत् इति अहं विभावयन् अत्र भवन्तं तत्र धन्यवादान् विज्ञापयामि। नमो नमः। सरलमानकसंस्कृतेन